वेङ्कटनायकः। सर्वदेवैकशरणम् सर्वदेवैकदैवतम् समस्तदेवकवचम् सर्वदेवशिखामणिः। इतीदम् कीर्तितम् यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यम् पापम् तस्य न विद्यते। राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादिभयम् नास्ति कदाचन। अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत्। रोगार्तो मुच्यते रोगाद् बद्धो मुच्येत बन्धनात्। यद्यदिष्टतमम् लोके तत्तत् प्राप्नोत्यसंशयः। ऐश्वर्यम् राजसन्मानम् भक्तिमुक्तिफलप्रदम् विष्णोर्लोकैकसोपानम् सर्वदुःखैकनाशनम्।